जय श्री कृष्णा, जय महेश, मैं श्री पलोड, आयु 8 वर्ष। ओम श्री परमात्मने नमः। श्रीमद् भगवत गीता अथ पञ्चदशोऽध्यायः। श्री भगवान उवाच, ऊर्ध्वमूलमदशाख अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। अधश्चोर्ध्वं प्रसितास्तस्य शाखा गुणप्रवृद्धा विषयप्रवादा। अधश्च मूलान्यनु सन्ततानि कर्मानुबन्धिनि मनुष्यलोके न रूपमस्येह तथोपलभ्यते नान्तो न चादर न च सम्प्रतिष्ठा। अश्वत्थमेनं सुविरूढमूलं मसङ्गशस्त्रेण दृढेन चित्त्वा ततः पदन्तत् परिमार्गितव्यं यस्मिन् गतान् निवर्तन्ति भूय तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्ति प्रसिता पुराणे। निर्माणमोहा जितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामा द्वन्द्वैर्विमुक्ता सुखदुःखसङ्गैर्गच्छन्ति मूढा पदमव्ययं तत् न तद्भासेते सूर्यो न शशाङ्को न पावक। यद्गत्वा न निवर्तन्ते तद्धाम परमं मम। ममेवांशो जीवलोके जीवभूत सनातन मनःषष्ठानिन्द्रियाणि प्रकृतिस्थानि कर्षति। शरीरं यदवाप्नोति यच्चाभिक्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि भाषयात्। श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चाय विषयानुपसेवते। उत्क्रामन्तस्य तं वापि भुञ्जानं वा गुणान्वितं द्विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुष। यतन्तो योगिनश्चैनं पश्यन्त्यात्मनिवस्थितं यतन्तोऽप्यकृतात्मानो नैनं पश्यन्ति चेतस। यदादित्यगतं तेजो जगद्भासयतेऽखिलं यच्चन्द्रमसि यच्चाग्नो तत्तेजोभिधिमानकम्। गामाविश्य च भूतानि प्राणिनां देहमाश्रित पुष्णामि चौषधि सर्वा सोमो भूत्वा रसात्मक। अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रित प्राणापानसमायुक्त पचाम्यनं चतुर्विधं। सर्वस्य चाहं हृदि सन्निवेष्टो मतः स्मृतिर्ज्ञानमपोहनं च। वेदेश्च सर्वे रहमेव वेद्यो वेदान्तकृतिवेदविदेव चाहं। द्वाविमो पुरुषो लोके क्षरश्चक्षर एव च। क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते। उत्तमः पुरुषस्तुन्यः परमात्मेत्युदारत। यो लोकत्रयमावश्य विभर्त्य वै ईश्वर यस्मत्क्षरमतीतोऽहम् अक्षराद्यपि चोत्तमः। अतोऽस्मि लोके वैदे च प्रतितः पुरुषोत्तमः। यो मामेवं सम्मूढो जानाति पुरुषोत्तमं ससर्वविद भजति मां सर्वभावेन भारत। इति गुह्यं तमं शास्त्रमिदमुक्तं मयानग। एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत। ॐ तत्सदिति श्रीमद्भगवद्गीता सुपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः सम्पूर्णम्।